मम शालानां श्री नरसिंह मेहता विद्यालय अस्ति। आदरणीय मुख्य अतिथिपर्वरा, आचार्यवर्या, पूजनीय गुरुचरणं, मम प्रिय मित्राणि च एवं छात्रा च, सौप्रथम अहं भवभद्य सादर प्रणाम। अद्य अस्माकं सर्वेषां कृते अत्यन्त हर्षस्य गौरवस्य च दिवस अस्ति, यत् अस्माकं विद्यालये संस्कृतखण्डस्य मङ्गलम् उद्घाटनं भवति। अस्मिन् शुभप्रसङ्गे अहं भवता सर्वेषां हार्दिक स्वागतं करोमि। पठतु संस्कृतं, वदतु संस्कृतं, जयतु संस्कृतं, जयतु भारतम्। संस्कृत केवल काचित् भाषा नास्ति, अपितु एषा अस्माकं संस्कृते संस्कृतकाराणां ज्ञानस्य च अमूल्यनिधिः अस्ति। एषा देवाणी कथ्यते। अस्माकं वेदा, उपनिषदा, भागवद्गीता, रामायणः, महाग्रन्थः च एतस्मावेव पवित्रभाषाया रचिताः सन्ति। अद्य यदा वयम् अस्मिन् नूतनवर्गखण्डे प्रविश्याम, तदा अस्माकम् उद्देश्य केवल नूतनाम् एका भाषा पठितुं नास्ति, अपितु अस्माकं गौरवशाली भूतकालेन विज्ञानेन च सह सम्बन्धः अस्ति। आधुनिक विज्ञानं संगणक जगत् अपि स्वीकरोति यत् संस्कृतवि स्पष्टता, व्याकरण, दृश्यता च परिपूर्णभाषा अस्ति। एषा वर्गखण्डस्य अस्माकं कृते ज्ञानस्य तव मन्दिरं भविष्यति, यत्र वयं संस्कृतस्य मधुरान् श्लोकना ज्ञानं शिक्ष्याम, अस्माकं महर्षिया विचारों एवं जीवनमूल्य च अवगमिष्याम, भाषा शुद्धति, एकाग्रता च विद्यस्याम। अहम् अस्माकम् आचार्य महोदया, प्रबन्ध समिते च हृदये कृतज्ञता ज्ञानयामि, ये अस्माय संस्कृतपाठायाम् एतादृशं सुन्दर वातावरण वर्गखण्डे च प्रदत्तम्। स एव अस्माकं संस्कृतशिक्षाणाम् अपि पारं प्रकटयामि, ये अस्मान् एतादेवावाणी प्रत्ये निश्यन्ति। आगच्छन्तु वयं सर्वे मिलित्वा अस्यन्त संस्कृतवर्गखण्डस्य पूर्णलाभं स्वीकुर्मः। अस्मान् संस्कृतकृति च अग्रे न्ययामः। पुनर्वारं भवता सर्वेषां कृते बहवः धन्यवाद। पुनः मिलाप। भारत माता जयतु। गुजरात सरकार शैक्षणिक विभाग, गुजरात राज्य संस्कृत बोर्ड द्वारा माननीय मुख्यमंत्री श्री भूपेन्द्रभाई पटेलना करकमळोथी संस्कृत सप्ताहનું आयोजन करवानुं लोकार्पण કરવામાં આવ્યું છે। આ યોજના અંતર્ગત માનનીય શિક્ષણ મંત્રી શ્રી દ્વારા વસંત પંચમીના પાવન અવસરે સંસ્કૃત કક્ષ રજિસ્ટ્રેશન માટેની ઓનલાઈન લિંક ખુલ્લી મૂકવામાં આવેલી હતી। ગુજરાત રાજ્યની શૈક્ષણિક સંસ્થાઓમાં સંસ્કૃતમય વાતાવરણનું નિર્માણ કરવા માટે વિવિધ સંસ્થાઓ પાસેથી અરજીઓ માંગવામાં આવી હતી। પ્રાપ્ત અરજીઓની ગુજરાત રાજ્ય સંસ્કૃત બોર્ડ દ્વારા સમીક્ષા કર્યા બાદ નિશ્ચિત સંસ્થાની પસંદગી કરવામાં આવી છે। આપને જાણ કરતા આનંદ થાય છે કે ગુજરાત સરકાર શૈક્ષણિક વિભાગ, ગુજરાત રાજ્ય સંસ્કૃત બોર્ડ દ્વારા આપણી સંસ્થાની સંસ્કૃત કક્ષ માટેની પસંદગી કરવામાં આવેલી છે, જે અંતર્ગત અમારી શાળા શ્રી નરસિંહ મહેતા વિદ્યાલય પણ સંસ્કૃત કક્ષનું આયોજન કરવામાં આવેલું છે। આ સંસ્કૃત કક્ષ માટેના ઉદ્ઘાટન માટે આપણે સૌ ભેગા થયા છીએ, તો આપણે સંસ્કૃત કક્ષને માણીશું। भाषा संस्कृतं भेदभाव विनाशकं खलु दिव्य भाषा संस्कृतम्।